आदि सतीनां गङ्गा यमुना कृष्णवेणी कावेरी ताम्रपर्यादि महानदीनां श्रीशैल सुरनिवास कैलासादीनां शैलानां गङ्गा यमुना सरस्वती इत्यादि महानदीनां श्रीशैल विद्याधर हेमकूटादि शैलानां तर्कमीमांसा न्याय वैशेषिक भाट प्राभाकरशास्त्राणां उद्योगस्थापद्रवणमेधानं जगन्माया विलासस्य सच्चिदानन्दविलासस्य परब्रह्मणः भूकिरणकला प्रभुनयोः चन्द्रसूर्ययोः सत्त्वरजस्तमोगुणात्मकत्रिलोकानां ब्रह्मणचतुर्मुखानां परमेश्वरः पञ्चमुखानां पुराणस्वामिनः षण्मुखानां सप्तऋषीणाम् अष्टवसूनां नवग्रहाणां दशावताराणाम् एकादशरुद्राणां द्वादशादित्यानां त्रयोदश विश्वेषां देवानां चतुर्दशमनूनां पञ्चदशाहुतीनां षोडशविद्यानां सप्तदश प्रजापत्यक्षराणाम् अष्टाविंशतिनक्षत्राणां त्रयस्त्रिंशत्कोटि देवतानां रमणीयपूजनानां गीर्वाणतरुणीनाम् अस्य मुहूर्तस्य स्वस्ति श्री क्रोधिनामसंवत्सरे दक्षिणायने हेमन्तऋतौ पौष्यमासे शुक्लपक्षे एकादश्यां वासरः वासरस्तु शुभवासरयुक्तायां शुभवासरं।